अथ शुक्रकवचम्। नमस्ते भार्गवश्रेष्ठ देवदानवपूजितः वृष्टिरोधप्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्धः शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डलमध्यस्थ स्वभाषा भसिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेदिह। अस्तं याते यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवः तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितम्। जीवपुत्राय यो विद्यां प्रादास्तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियम्। राज्यकामो लभेत् राज्यम् स्त्रीकामः श्रियमुत्तमाम्। भृगुवारे पठेत्येन पाठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेत् भृगुनन्दनम्। रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः। अथ शुक्रकवचम्। नमस्ते भार्गवश्रेष्ठ देवदानवपूजितः वृष्टिरोधप्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्धः शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डलमध्यस्थ स्वभाषा भसिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेदिह। अस्तं याते यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान्
विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराज्यप्रदो जीवः तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादास्तस्मै नमो नमः नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम् पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियम् राज्यकामो लभेत् राज्यम् स्त्रीकामः श्रियमुत्तमाम् भृगुवारे पठेत्येन पाठितव्यं समाहिते अन्यवारे तु होरायां पूजयेद् भृगुनन्दनम् रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः। अथ शुक्रकवचम् नमस्ते भार्गवश्रेष्ठ देवदानवपूजितः वृष्टिरोधप्रकर्त्रे च वृष्टिकर्ते नमो नमः देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्धः शङ्करो लोकशङ्करः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभाषा भसिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेदिह अस्तं याते यरिष्टं स्यात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराज्यप्रदो जीवः तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादास्तस्मै नमो नमः नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्
पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियम् राज्यकामो लभेत् राज्यम् स्त्रीकामः श्रियमुत्तमाम् भृगुवारे पठेत्येन पाठितव्यं समाहिते अन्यवारे तु होरायां पूजयेत् भृगुनन्दनम् रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः। अथ शुक्रकवचम्। नमस्ते भार्गवश्रेष्ठ देवदानवपूजितः वृष्टिरोधप्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानीपितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्धः शङ्करो लोकशङ्करः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभाषा भसिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेदिह। अस्तं याते यरिष्टं स्यात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवः तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादास्तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियम् राज्यकामो लभेत् राज्यम् स्त्रीकामः श्रियमुत्तमाम् भृगुवारे पठेत्येन पाठितव्यं समाहिते अन्यवारे तु होरायां पूजयेत् भृगुनन्दनम् रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः। अथ शुक्रकवचम्।
नमस्ते भार्गवश्रेष्ठ देवदानवपूजितः वृष्टिरोधप्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्धः शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डलमध्यस्थ स्वभाषा भसिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेदिह। अस्तं याते यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवः तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादास्तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियम्। राज्यकामो लभेत् राज्यम् स्त्रीकामः श्रियमुत्तमाम्। भृगुवारे पठेत्येन पाठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेत् भृगुनन्दनम्। रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः। अथ शुक्रकवचम्। नमस्ते भार्गवश्रेष्ठ देवदानवपूजितः वृष्टिरोधप्रकर्त्रे च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्धः शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डलमध्यस्थ स्वभाषा भसिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेदिह। अस्तं याते यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान्
विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराज्यप्रदो जीवः तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादास्तस्मै नमो नमः नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम् पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियम् राज्यकामो लभेत् राज्यम् स्त्रीकामः श्रियमुत्तमाम् भृगुवारे पठेत्येन पाठितव्यं समाहिते अन्यवारे तु होरायां पूजयेत् भृगुनन्दनम् रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः।